ముందుగా గణపతికి సంబంధించినటువంటి విశేషమైన స్తోత్రం ఉన్నది. అది అథర్వ వేదంలో చెప్పబడ్డటువంటి అథర్వ శీర్ష ఉపనిషత్తు. ఆ ఉపనిషత్తుతో ఈ యొక్క స్తోత్ర పారాయణ కార్యక్రమాన్ని ప్రారంభం చేద్దాం. ఓం भद्रं कर्णेभिः शृणुयाम देवाः भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येम भद्रं पश्येम अक्षभिर्यजत्राः अक्षभिर्यजत्राः स्थिरैरङ्गैः स्थिरैरङ्गैः सुष्टुवागुंसस्तनूभिः सुष्टुवागुंसस्तनूभिः यसेम देवहितय्यदायुः देवहितय्यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर् दधातु स्वस्ति नो बृहस्पतिर्दधातु ॐ लं ॐ लं नमस्ते गणपतये नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं त्वं साक्षादात्मासि नित्यं रतं वच्मि रतं वच्मि सत्यं वच्मि सत्यं वच्मि अमत्वं मा अववक्तारम् अववक्तारम् अवश्रोतारम् अवश्रोतारम् अवधातारम् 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 अवानुचानमवशिष्यम् अवानुचानमवशिष्यम् अवपश्चात्तातु अवपश्चात्तातु अवपुरस्तात् अवपुरस्तात् अवोत्तरात्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् अवाधरात्तात् सर्वतो मां पाहि सर्वतो मां पाहि पाहि समन्तात् पाहि समन्तात् त्वं वाङ्मयस्त्वञ्चिन्मयः त्वं वाङ्मयस्त्वञ्चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वमानन्द्वमयस्त्वं त्वमानन्दमयस्त्वं ब्रह्ममयः ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयलयमेष्यति सर्वं जगदिदं त्वयलयमेष्यति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्ये
प्रत्येति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं अवस्थात्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यम् त्वं मूलाधारस्थितोऽसि नित्यम् त्वं शक्तित्रयात्मकः त्वं शक्तित्रयात्मकः वां योगिनोऽध्यायन्ति नित्यम् वां योगिनोऽध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं ब्रह्मा त्वं विष्णुं त्वं विष्णुं त्वं विष्णुः त्वं विष्णुः त्वं रुद्रः त्वं रुद्रः त्वं इन्द्रः त्वं इन्द्रः त्वं अग्निः त्वं अग्निः त्वं वायुः त्वं वायुः त्वं सूर्यः त्वं सूर्यः त्वं चन्द्रमाः त्वं चन्द्रमाः त्वं ब्रह्म भूर्भुवस्सुवरो त्वं ब्रह्म भूर्भुवस्सुवरो गणादीन् पूर्वमुच्चार्य गणादीन् पूर्वमुच्चार्य वर्णादीस्तदनन्तरम् वर्णादीस्तदनन्तरम् अनुस्वारः परतरः अनुस्वारः परतरः अर्धेन्दुलसितम् अर्धेन्दुलसितम् तारेण रुद्धम् तारेण रुद्धम् एतत्तव मनुस्वरूपम् एतत्तव मनुस्वरूपम् नकारः पूर्वरूपम् नकारः पूर्वरूपम् अकारो मध्यमरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् बिन्दुरुत्तररूपम् नादसन्धानम् नादसन्धानम् संहिता सन्धिः संहिता सन्धिः सैषा गणेशी विद्या सैषा गणेशी विद्या गणकऋषिः गणकऋषिः निचद्र निचुद्गायत्री छन्दः निचुद्गायत्री छन्दः गणपतिर्देवता गणपतिर्देवता ॐ ॐ गं गणपतये नमः गणपतये नमः एकदन्ताय विद्महे एकदन्ताय विद्महे वक्रतुण्डाय धीमहि वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तम् एकदन्तं चतुर्हस्तम् पाशमङ्कुशधारिणम् आशमङ्कुशधारिणम् रदं च वरदं हस्तैर्बिभ्राणम् मूषकध्वजम् रदं च वरदं हस्तैर्बिभ्राणम् मूषकध्वजम् रक्तं लम्बोदरम् रक्तं लम्बोदरम् शूर्पकर्णकम् शूर्पकर्णकम् रक्तवाससम् रक्तवाससम् रक्तगन्धानुलिप्ताङ्गम् रक्तगन्धानुलिप्ताङ्गम् रक्तपुष्पैः सुपूजितम् रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनं देवम् भक्तानुकम्पिनं देवम् जगत्कारणमच्युतम् जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यम् एवं ध्यायति यो नित्यम् स योगी योगिनां वरः स योगी योगिनां वरः ॐ नमो व्रातपतये नमो व्रातपतये नमो गणपतये नमो गणपतये नमः
प्रमदपतये नमः प्रमदपतये नमस्ते अस्तु लंबोदराय नमस्ते अस्तु लंबोदराय एकदंताय एकदंताय विघ्नविनाशिने विघ्नविनाशिने शिवसुताय शिवसुताय श्रीवरदमूर्तये नमो नमः श्रीवरदमूर्तये नमो नमः इति चाला प्रशस्तमैन स्तोत्रमु అధర్వ వేదంలో చెప్పబడ్డటువంటి మహాగణపతి యొక్క అధర్వ శీర్ష ఉపనిషత్తు ఎలా వస్తాయో ఇప్పుడు ఈ ఫలశ్రుతిలో మనం తెలుసుకుందాం. ఓం ఏతదధర్వ శిరో యోధీతే సబ్రహ్మ భూయాయ కల్పతే సర్వతః సుఖమే ధతే సర్వ విఘ్నైర్న బాధ్యతే సపంచ మహాపాతక ఉపపాతకాత్ ప్రముచ్యతే సాయమధీయానః దివసకృతం ఆపన్నాశయతి రాతరధీయానో రాత్రికృతం పాపన్నాశయతి సాయం ప్రాతః ప్రయుంజానః పాపః పాపో భవతి ధర్మార్థకామమోక్షం చ విందతి ఇదమధర్వశీర్షమశిష్యాయ న ధేయం యో యది మోహాద్ దాస్యతి సపాపీయాన్ భవతి సహస్రావర్తనాద్యం యం కామమధీతే తంతమనేన సాధయేత్ అనేన గణపతిమభిషించతి సవా అగ్ని భవతి చతుర్ధ్యా మనస్నం జపతి సవిద్యావాన్ భవతి ఇత్యథర్వణవాక్యం బ్రహ్మాద్యాచరణం విద్యాత్ బిభేతి కదాచనేతి యో దూర్వాంకురైర్యజతి సవై శ్రవణోపమో భవతి యోలాజైర్యజతి సయశోవాన్ భవతి సమేధావాన్ భవతి యో మోదక సహస్రేణ యజతి సవాంఛిత ఫలమవాప్నోతి యస్సాధ్య సమిద్భిర్యజతి ససర్వం లభతే అష్టౌ బ్రాహ్మణాన్ సమ్యక్ గ్రాహయిత్వా సూర్యవర్చస్వీ భవతి సూర్యగ్రహే మహానద్యాం ప్రతిమా సన్నిధౌ వా జప్త్వా స
సిద్ధమంత్రో భవతి మహావిఘ్నాత్ ప్రముచ్యతే మహాదోషాత్ ప్రముచ్యతే మహాపాపాత్ ప్రముచ్యతే సర్వవిద్ భవతి సర్వవిద్భవతి య ఏవం వేద ఇత్యుపనిషత్ భద్రం కర్ణేభి శృణుయామ దేవాః భద్రం పశ్యేమాక్షభిర్యజత్రాః స్థిరైరంగైః స్తుష్టువాగుంసస్తనూభిః యసేమ దేవహితం యదాయుః స్వస్తి న ఇంద్రో వృద్ధశ్రవాః స్వస్తి నః పూషా విశ్వవేదాః స్వస్తి నస్తార్క్ష్యో అరిష్టనేమిః స్వస్తి నో బృహస్పతిర్దధాత్ ఓం శాంతి శాంతి శాంతిః ఓం శాంతి శాంతి శాంతిః. చాలా గొప్ప స్తోత్రము అథర్వశీర్ష గణపతి స్తోత్రము. ఈ స్తోత్రాన్ని రోజు ఎవరు వింటారో వారికి సకల కార్యార్థ సిద్ధి కలుగుతుందని అథర్వవేద సిద్ధాంతం చెప్తుంది.